श्रीगुरुभ्यो नमो नमः। अथ सुमध्विजयः पञ्चमः सर्गः। वेदान्तविद्या निजराज्यपालने सङ्कल्प्यमानो गुरुणा गरीयसि अधभ्रचेत अभिषिच्यते सवारिभिर्वारिजपूरितैरथ। आनन्दरूपस्य परस्य पात्रैरानन्दसन्धा शास्त्रकृत्सयत आनन्दतीर्थेति पदं गुरोरितं बभूव तस्याद्यनुरूपरूपकम्। कदाचिदत्रोपययौ यतिस्सक् गोविन्दबुद्धेर्बहुशिष्यसंवृत्तः मुष्य शिष्या अनुमानशिक्षित सदा जिगीषन् गुरुबुद्धिमुद्धता विदासुतात् वेद्यत् मानमत्र प्रायुज्यता सुप्रतिपक्षभीषणम् अखण्डयद्व्यक्तमखण्डधीरित् सपक्षदक्षफणिनं विराडिव अथापि मिथ्यात्मतत्त्वतो विवादनिर्मुक्त वदित्यवादितैः। अनेन सत्यं विमतं मतत्वं यथा घटादीत्यनुमान्यगद्यत् हेतोरतिव्याप्तिरवादितैर्यत् सकौतकैः सुवर्णमसाव विस्मयः न शक्तिरूप्यादिमत् यदन्यथा मतं तद्वदञ्जिगायतां तत्वेत्य सत्त्वे विमते वदंस्तदप्रतिष्ठान् प्रतिवादकस्वयं विजित्य विश्वान् विदुषां स्वभास्वस् जगावनाम्नाप्यनुमानतीर्थताम् समस्तवादीन्दगजप्रभङ्गश्चरण्यवन्यां प्रतिपक्षकाङ्क्षया वेदद्विषं प्रथमसमाय सवालिसीमोऽत्र स बुद्धिसागरः तस्योरुदुर्भवतो जिगीषे निशातमादत्तमुकुन्दधीर्धृतम् स्वशिष्यहस्तेन मठान्तरे स्वक्षरक्षं सुखतीर्थमार्गणं जैत्रं त्यजित्य सुकुतूहलाकुल दृढां कुलं प्रत्वरितं निशामय अवन्दतोपेत्य गुरुं गरिष्ठे सरूप्यपीठ यतनोत्तमस्थितम् तवारिसिंहस्य गिरं गरीयसे मखण्डयत् पण्डितमण्डलान्तरे तीक्ष्णेन वाक्येन वितेन देहेन वेगिना गदां शरेणेव विशारदो मुहुः असावसो यन्द्विनवक्प्रकार विचिक्लृपत्कञ्चिदर्थमुच्चकैः जगद्विषये तिष्ठजे ससंशयस्तावज्जनो यतः पूर्णचेतसः विकल्पकोटिरथखण्डयन् धृतं रजेदकं स्वयं प्रवन्मतिः नमस्ते त्रिमुखे विशुद्धया गवाश्रित विष्णुपदं सास्पदम् अगाधनात्मन्यतिवेलमुद्धत तिरस्कृताशेष सरस्वती ततिं कामन्महा न सकुम्भसम्भवोर्लघूचक रेत्यपि बुद्धिसागरं श्व एव वादोस्त्विति वादिनौक वद्योत्तरं भाति यदीर्यतामिति मध्वे ब्रुवाणे मततौ जितो सनिष्ठिकायापि शापदायनात् बुद्ध्यब्धिना वादिवर्ण्यचार्जित जय श्रियम्भूपरिवर्तिनाचिरात् अहो मुहूर्तादयमप्रयत्नमवाप्तवानित्यति विस्मितं जनैः व्याख्यान् कदाचिन्मणिवद्विनिर्मित भाष्यं जनैः सर्ग शारदैर्वृता उवाच वाचं परिहासः समोदतीर्थसुरमोददायिनीं सश्रोत्रभावेऽप्यविचारिते भाषातिसन्तु च विशुद्धबुद्धिभिः निगृह्य गूढाग्रोहमग्रमेत मान्योन्मयोन्योन्यमहो न दृश्यते इति ब्रुवाणे मदतौ इति ब्रुवाणे प्रतिपादयत् भाष्येऽत्र दोषान् प्रबलान् मुहुर्मुहुः तस्मिंस्तु विस्मयरधियोऽभियत्नतो नस्तेय सत्परिहरं निवाननि नन्नस्य सूत्रस्य परोर्थ उच्यतां यद्भाष्यमात्रं बहुधा तदास्यते भवादृशय्यः कविभिर्न दोष्यत् कथं च नेत्योचुरिमेव च स्विना अक्लिष्टशब्दान्वयमेष सम्भव सूत्रार्थमुच्चैर्वचनं तवाददे मानीकृतां न्याययुतस्मृतिक्षणादेश्यत् कथा ताण्डवसूत्रधारकं बुभुत्सयामत्सरवर्जिताञ्जन् संवत्सरान् वा विजिगीषयावत् श्रुतप्रवेदानतितर्क्यात् हुब्भङ्ग्यानयाभङ्गमुपानिनाय सः कदाचिदेशं सौम्यत् समध्यगेह यवरप्रसेदि
हितोः कुतश्चिद्विमति प्रतोभ्यं गुणाब्धिर्लुब्धः प्रसीदति तेजोमृतं नन्दन गात्रपात्रगं नेत्राञ्जलिभ्यामपि सदा व्ययम् विद्यां सुधां चास्य वचो महाघटे पूर्णामसौ कर्णकुटेन पंडितः लीला विवादे गुरुना जगद्गुरु प्रसंगतस्तत्र च तादृशे सति सूत्रार्थ विच्छेद कुरु भाष्यमञ्जस्त्याक्षेपपूर्वं गुरुरभ्यधादिमम् विधावनात्रं तदुपाददे तदा पयो यथाच्छं परं मत्सहंसराट् तल्लीनमाक्षेपमुखैक्षताफलं वारी वसन्तो हि गुणांशतोषिणः वैराग्यवैयक्तपूर्वकयुक्तो गुणैः पारमहंसभूषणे ज्येष्ठो यतिर्लिकुचान्वयोद्भवस्तम्भोरिभक्तिः सकचिदब्रवीत् विरोधि वेदान्तकृतान्त पदाभाष्यादिकं चेत् ततस्थिताक्षते अस्मभ्यमाचक्षवेक्षितं भावन्तु सूत्रोपनिषद्विवक्षितम् नित्यस्य वाचा शरदे प्रवासित यदाखिलाशा शुभपूर्णया बभौ प्रमोदतीर्थानचन्द्रचन्द्र व्याख्याभिधा विष्णुपदप्रकाशिनी जेष्यन् कदाचिन् किल कालपालिकां प्रयालोच्युतबुद्धिना सह समग्रधीर्मण्डितविष्णुमं विष्णुं जगन्मं माननामसः अनेन दीक्षाप्रदात्र मुहूर्तते प्रभुक्ते कदलीवलोचये अनेरनिन्यत्तमदा विस्मयस्तवार्यवर्य विजने वदद्गुरुः भिक्षावसाने द्विषदादिकैः फलैः पवृत्तैः परिपूरिते पितेः तन्नोदरे नास्ति करिष्ठः कथं स्वचित्तसत्यो धनं भवानिति अङ्गुष्ठमात्रं जठरे प्रतिष्ठितं जाज्वल्यमानं मम जातवेदसं नित्यं हितं विश्वदां च वित्ततं विश्वेश चेता इति सोऽब्रवीत् तदा पर्याकुलानेक सरस्वती तथि न्यायोपपन्नान् विविधार्थसंहिताधित्य देशांश्च यांच चारुतीरसौ जगामाभिमते न वर्तमना स्वहेलया पार्थिवव्रजानिधिशुद्धिकां केरळभूषणायिताम् पयस्विनीं प्रेक्ष्य पथिद्विजार्चितां सम्भाविनीमस्मरदत्र चण्डिकाम् ततः क्रमेण प्रचनुपेति वा न तं तवेन्दीवरसुन्दरच्छविम् अभोजनभं श्रीवल्लभं श्रीमदन्तसत्पुरे वेदान्तसूत्रान् कृतान्तविद्महो व्याख्यादसौ शिष्यगण हि संसदि विलक्षणं जीवगुणार्णवं ब्रह्माच्युताख्यं प्रतिपादयन् मुहुः अप्रांशुनुत्पपदाधिवादश सशङ्करो वैरपरायण पुनः न सूययो चेत्रमनतिक्रमसूत्रार्थवादो कृतभाष्यकेष्विति वदोत्तरं भाति यदीह कुर्मः भाष्यं कृतिर्नास्ति हि दण्डवारिता जगद्गुरुर्मितितां गुरोर्गिरं जनः समस्तभिनन्दसस्मितां प्राज्ञैर्महापुरुष सर्वलक्षणे सम्पन्नदेहो यतिरिमिते प्रभौ परे प्रभस्य प्रियतिभिः न तादृश स्फिन्मात्रसंशयं सननत्र चक्रिरे स्फिदूषणानि प्रतिपादय जलं सम्पूर्णसङ्ख्ये स्मत्
क्ष्मशास्त्रतः तदन्नसंगण्डनं सौम्यदत्तसक्षमोऽसौ प्रकृतिर्दिशासतः स्नात्वा त्रवेतीर्थधीरेष्वगन् पान्तीर्थे सुतीर्थे सुखतीर्थ अप्लुतः समुद्रस्थे सेतौ च निबज्य विष्णवेष्टि अनाथाय नमश्चकार सः तमाव्रजन्तं यतिवेशधारिणं दण्डं प्रकाश्य सन्तभाषत खण्डेत दण्डो यदि चण्डनाथया त्वं दण्डको वन्द्यवागिति लज्जानदस्वार्थमथार्थयन्नसन्पक्षदा विजनादिकैस्तत् आनन्दयन् पदनेन्दुना जगत्तं दृष्टिकप्रज्ञानिदेहिदारिति याया प्रसक्ता परिषत्सु पुरुष विद्या विविधैः समागम सतासु तासु प्रतिभातिकासु विद्यासु विद्याधिपति जिगायतान् अचाल्यमान स गुरुः स चापलैरसज्जन् मामबलीयसामिह उवासवासांश्चतुरो सिंहो गुहान्तोपगतशूनामिव शृङ्गारसिन्धुं सबुजङ्गशाय श्रीरङ्गवासं कृतमङ्गलं सतां मन्दधीर्देवमुं तथाजत् कवेरकन्यायिमवायुसेवितं तपोनिवृत्तः परमे पूरुषं प्रणं नानायतनेषु सञ्चरन् प्रकाशयन् स्वातिशयानं शानाशामुजीत्य प्रये वसौक्रमा ततस्ततो विस्मितलोचनैर्नरैर्निरेशमान् सुलक्षणाकृतिः ग्रामोत्तमान् प्राप्य पयस्विनी तट विवेश देवायतनं सकिञ्चन आदित्यधर्मेण षटङ्गमा तदर्थसम्पन्नः निर्णयान्विताः प्रापुर्द्विजेन्द्रस्तमः पूर्वपौरुषं जिज्ञासवस्तु प्रतितं जगत्त्रयी सुस्मितेन्दुमरविन्दलोचनं स्वर्णवर्णं भद्रभाषणं पीतभूषमपि विश्वभूषणं तं दिदृक्षुरलमापतज्जनः विद्योरुद्युतिधीरतारकतिरस्कारे पतङ्गायितो दुर्वारीभकुतर्ककुम्भल सिंहप्रबर्हायितः लोलालोकलोककुमुदिनी संलालनेभ्यायितः तं तन्मण्डलमण्डनायित वपुस्वां तीर्थो बभौ इति श्रीमत्कविकुलतिलक श्रीत्रिविक्रम पंडिताचार्य श्रीनारायण पंडिताचार्य विरचिते श्रीमत्सुमत् आनन्दाङ्के पञ्चमः सर्गः श्रीकृष्णार्पणमस्तु।